ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। ऐषमः प्रथमोऽयं मन की बात कार्यक्रमः अस्ति। अमृतकालेऽस्मिन् नूतनोत्साहः नूतनः हिल्लोलश्चास्ति। दिनद्वयपूर्वम् अस्माभिः देशवासिभिः 75तमः गणतन्त्रदिवसः महता उत्साहेन मानितः। वर्षेऽस्मिन् अस्मदीयस्य संविधानस्य सर्वोच्चन्यायालयस्य चापि 75 वर्षाणि जायन्ते। अस्माकं लोकतन्त्रस्य एते उत्सवाः लोकतन्त्रस्य मातृत्वेन भारतं सुदृढतरं कुर्वन्ति। भारतस्य संविधानम् एतावता गहनविमर्शेन सन्नद्धीकृतमस्ति यदेतत् जीवत्प्रलेखत्वेन मान्यते। अस्यैव संविधानस्य मूलसंस्करणे 3 अध्याये भारतस्य नागरिकाणां मौलिकाधिकाराः वर्णिताः सन्ति। एतच्च अतीव रोचकमस्ति यत् 3 आरम्भे अस्माकं संविधाननिर्मातृभिः भगवतः श्रीरामस्य मातुः सीतायाः लक्ष्मणवर्यस्य च चित्रेभ्यः स्थानं प्रदत्तमासीत्। भगवतः श्रीरामस्य शासनमपि अस्माकं संविधाननिर्मातॄणां कृते प्रेरणास्पदम् अवर्तत। अनेनैव जान्युआरी मासस्य 22 दिनाङ्के अयोध्यायां मया देवाद्देशं यावत् अपि च रामात् राष्ट्रं यावत् चेत्यस्य उल्लेखः विहितः आसीत्। सखायः अयोध्यायां विहितेन प्राणप्रतिष्ठानुष्ठानेन देशस्य कोटिजनाः एकसूत्रेण बद्धाः इव प्रतीयन्ते। सर्वेषां भावाः समानाः, सर्वेषां भक्तिः समाना। रामः सर्वेषां वचनेषु सर्वेषां हृदयेषु चापि समाहितः अस्ति। देशस्य अनेकैः नागरिकैः अस्मिन् अवधौ बहूनि रामस्तोत्राणि गायित्वा श्रीरामचरणयोः अर्पितानि सन्ति। जान्युआरी मासस्य 22तमस्य दिवसस्य सन्ध्यायाम् अखिलदेशेन रामज्योतिः प्रज्वालितं दीपोत्सवश्च आचरितः। अस्मिन् काले देशेन समूहभावस्य शक्तिः अनुभूता, या हि विकसित भारतस्य कृते अस्माकं संकल्पानां प्रमुखाधारः अत्यस्ति। मया देशवासिनः अध्यर्थिताः आसन् यन् मकरसंक्रान्तितः जान्युआरी मासस्य 22 दिवसं यावत् स्वच्छताभियानम् आचरितव्यम्। लक्षशैः जनैः श्रद्धाभावेन स्वीयक्षेत्रस्थानां धर्मस्थलानां स्वच्छीकरणं विहितमिति ज्ञात्वा अहम् अतीवानन्दम् अनुभवामि। अनेकैः जनैः मत्कृते एतत् सम्बद्धानि चित्राणि दृश्याङ्कितपट्टिकाश्च प्रेषिताः सन्ति। एषा भावना नैव रोधव्या, एतदभियानं च नैव स्थगितव्यम्। सामूहिकतायाः एषैव शक्तिः अस्माकं देशं सफलतायाः नूतनशिखरेषु स्थापयिष्यति। मम प्रियाः देशवासिनः, वर्षेऽस्मिन् जान्युआरी मासस्य 26 दिनस्य सामूहिकप्रयाणम् अतीवाद्भुतम् आसीत्। परं सर्वाधिका चर्चा तु प्रयाणे महिलाशक्त्याः प्रदर्शनस्य अवर्तत। कर्तव्यपथि यदा केन्द्रीयसुरक्षाबलानां दिल्ल्यारक्षिबलानां च महिलादलाभ्यां पदसञ्चलनम् आरब्धं तदा सर्वे गर्वपूरिताः सञ्जाताः। महिलावाद्यवृन्दस्य उत्कृष्टं समन्वयं दृष्ट्वा देशविदेशेषु जनाः भावाविष्टाः सञ्जाता। समये अस्मिन् प्रयाणे सहभागिषु 20 वृन्देषु 11 वृन्दानि तु केवलं महिलानामेव आसन्। अस्माभिः दृष्टं यद् याः अपि चलानुकृतयः निर्गताः तासु सर्वाः अपि कलाकाराः महिलाः एवासन्। ये सांस्कृतिककार्यक्रमाः सञ्जाताः तेष्वपि प्रायः 1,500 पुत्र्यः सहभागिन्यः अभवन्। अनेकाः महिलाकलाकाराः शङ्खनादस्वरं पणवसदृशानि भारतीयवाद्ययन्त्राणि वादयन्ति स्म। DRDO इत्यनेन या चलानुकृतिः प्रदर्शिता तयापि सर्वेषां ध्यानम् आकृष्टम्। तत्र दर्शितं यत् कथं महिलाशक्तिः जलस्थलनभः साङ्गणिकान्तरिक्षसमवेतेषु
सर्वेषु क्षेत्रेषु देशस्य रक्षणं करोति। एकविंश शताब्द्याः भारतम् एवमेव महिला सन्नीतस्य विकासस्य मन्त्रेण अग्रे सरति। सखायः, भवद्भिः कतिपयदिनपूर्वम् अर्जुन अवार्ड समारोहः अपि अवश्यं दृष्टः स्यात्। कार्यक्रमे अस्मिन् राष्ट्रपतिभवने देशस्य अनेकाः प्रतिभाशालिनः क्रीडकाः क्रीडालवश्च सम्मानिताः। अत्रापि येन एकेन वृत्तेन जनानां ध्यानमाकृष्टं तत् अर्जुन अवार्ड प्राप्तकर्त्र्यः पुत्र्यः तासां च जीवनवृत्तमासीत्। अस्मिन् समये 13 महिला क्रीडकाः अर्जुन पुरस्कारेण सम्मानिताः सन्ति। एताभिः महिला क्रीडिकाभिः अनेकासु बृहत् प्रतियोगितासु भागः गृहीतः। भारतस्य ध्वजारोहणं च विहितम्। एतेषाम् ऊर्जस्विनां प्रतिभाशालिनां च क्रीडकानां पुरतः शारीरिकानि आर्थिकानि च आह्वानानि बाधात्वेन नैव स्थातुम् अपारयन्। परिवर्तनशीलेऽस्मिन् समये अस्माकं देशस्य पुत्र्यः महिलाश्च प्रत्येकं क्षेत्रे विस्मयं प्रदर्शयन्ति। अन्यदेकं क्षेत्रं यत्र महिलाः विस्मयं प्रदर्शयन्ति तत् स्वयं साहाय्य समूहानां क्षेत्रमस्ति। अद्यत्वे देशे महिला स्वयं साहाय्य समूहानां संख्या कार्यव्याप्तिश्च बहु विस्तारिता अस्ति। तद्दीनं दूरं नास्ति यदा प्रत्येकं ग्रामे क्षेत्रेषु नमो ड्रोन भगिन्यः कलत्रयानेन क्षेत्रेषु कृषिकार्येषु साहाय्यं कुर्वत्यः दृश्यमानाः भविष्यन्ति। अहम् उत्तर प्रदेशस्य बहराइच जनपदे स्थानीय सामग्रीणाम् उपयोगेन जैव उर्वरकाणां जैव कीटनाशकानां च उत्पादयित्रीणां महिलानां विषये ज्ञातवान् अस्मि। नीबिया बेगमपुर ग्रामे स्वयं साहाय्य समूह संबद्धाः महिलाः गोमयानां निम्बपत्राणां विविधौषधीनां च मिश्रणेन जैवोर्वरकम् उत्पादयन्ति। एवमेव एताः महिलाः आर्द्रकस्य, लशुनस्य, पलाण्डूनां, मरिचानां च पेषणेन जैविकं कीटनाशकमपि निर्मान्ति। एताभिः महिलाभिः मिलित्वा उन्नति जैविक इकाई नामिका संस्था घटिता अस्ति। एषा संस्था जैवोत्पादानां निर्माणे एतासां महिलानां साहाय्यं करोति। ताभिः निर्मितानां जैव उर्वरकाणां कीटनाशकानां च वाञ्छा सततं वर्धमाना अस्ति। अद्यत्वे समीपस्थानां ग्रामाणां प्रायशः 6,000 कृषकाः ताभ्यः जैवोत्पादान् क्रीणन्ति। एतेन स्वयं साहाय्य समूह संबद्धानां महिलानाम् अर्जनम् एधितमस्ति। तासाम् आर्थिक दशा चापि सुदृढ़ा सञ्जाता अस्ति। मम प्रियाः देशवासिनः, मन की बात प्रसारणे वयम् एतादृशानां देशवासिनां प्रयासान् सम्मुखम् उपस्थापयामः ये निस्वार्थभावेन समाजं देशं च शक्तं कर्तुं संलग्नाः सन्ति। एतस्यां स्थितौ यदा दिनत्रयपूर्वमेव देशेन पद्मसम्मानानां घोषणा विहिता तदा मन की बात सन्दर्भे एतादृशानां जनानां चर्चा स्वाभाविकी एव। अस्मिन् समयेपि अनेकाः एतादृशाः देशवासिनः पद्मसम्मानैः सभाजिताः यैः समाजे आमूल परिवर्तनं कर्तुं कार्यं विहितमस्ति। एतेषां प्रेरणास्पदानां जनानां जीवनयात्रा विषये ज्ञातुं देशे सर्वत्र बहु जिज्ञासा दृष्टा अस्ति। जनसंपर्क माध्यमानां शीर्षवृत्तेभ्यः, वृत्तपत्राणां च प्रथमपृष्ठेभ्यः दूरमेते जनाः प्रचारं विनैव समाजसेवायां प्रवृत्ताः अवर्तन्त। एतेषां जनानां विषये वयं पूर्वं कदापि किमपि च नैव द्रष्टुं श्रोतुं वा अपारयाम। परम् अधुना अहं प्रसन्नोऽस्मि यत् पद्मसम्मानानां घोषणानन्तरम् एतादृशानां जनानां चर्चा सर्वत्र सञ्जायते। जनाः तेषां विषये अधिकाधिकं ज्ञातुं प्रयतन्ते। पद्मसम्मानैः सभाजितानां जनानाम् अधिसंख्यं स्वस्वक्षेत्रेषु अतीव विलक्षणं कार्यं करोति। यथा कश्चित् रोगी परिचर्यावाहनम् उपलब्धं कारयति, अन्यश्च निराश्रितानां कृते आश्रयस्य व्यवस्थां करोति, केचन सहस्राधिकानां वृक्षाणां रोपणेन प्रकृतिसंरक्षणस्य प्रयासेषु प्रवृत्ताः सन्ति। एकः एतादृशः अप्यस्ति येन तण्डुलानां 50,600 प्रकाराणां संरक्षणं विहितमस्ति।
एकेन च मादकद्रव्याणां मदिरादीनां च व्यसननिवारणार्थं समाजे जागृतिः प्रसार्यते। केचन जनाः स्वयं साहाय्य समूहैः विशेषतश्च महिला शक्तिः अभियानैः जनान् संयोजयितुं प्रवृत्ता अस्ति। एतेषां सम्मानानां प्राप्तकर्तृषु 30 मिताः महिलाः सन्ति इत्यनेनापि देशवासिषु बहूत्साहः दृश्यते। एताः महिलाः आधारस्तरेषु स्वीयेन योगदानेन समाजं देशं च अग्रे नयन्ति। सखायः पद्मसम्मानावाप्तृषु एकैकस्य योगदानं देशवासिनां कृते प्रेरणास्पदम् अस्ति। अस्मिन् समये सम्मानाधिगन्तृषु बहुसंख्या तेषामस्ति ये शास्त्रीय नृत्य, शास्त्रीय संगीत, लोकनृत्य, नाट्यस्तोत्रादीनां जगति देशस्य नाम प्रकाशयन्ति। प्राकृत, मालवी, लम्बाडी भाषासु उत्तमकार्यकर्तृभ्यः अपि एषः सम्मानः प्रदत्तः। विदेशानामपि अनेके जनाः पद्मपुरस्कारैः सभाजिताः सन्ति। येषां कार्यैः भारतीय संस्कृतिः दायश्च नूतनेषु शिखरेषु आरोहतः। एतेषु फ्रांस, ताइवान, मेक्सिको, बांग्लादेशानां चापि नागरिकाः सम्मिलिताः सन्ति। सखायः अहं बहु प्रसन्नोऽस्मि यद् विगत दशके पद्मसम्मानानां व्यवस्था सर्वथा परिवर्तिता अस्ति। साम्प्रतमिदं जनपद्मं सञ्जातम्। पद्मसम्मानानां प्रदानव्यवस्थायां बहु परिवर्तनमपि सञ्जातम्। अधुना एतेषु जनानाम् आत्मनामाङ्कनस्य अवसरः अप्यस्ति। एतेनैव कारणेन 14,200 वर्षस्य तुलनायां समये अस्मिन् 28 गुणाधिकानि नामाङ्कनानि अवाप्तानि। एतेन ज्ञायते यत् पद्मसम्मानानां प्रतिष्ठा, विश्वसनीयता, ताञ्च प्रति सम्मानः प्रतिवर्षम् एधमानः वर्तते। अहं पद्मसम्मानैः पुरस्कृतानां सर्वेषां कृते पुनः स्वीयाः शुभकामनाः प्रकटयामि। मम प्रियाः देशवासिनः, कथ्यते यत् प्रत्येकं जीवनस्य किमपि लक्ष्यं भवति। प्रतिजनं च किमप्येकं लक्ष्यं साधयितुं शरीरं धारयति। एतदर्थं जनाः पूर्णनिष्ठया स्वकर्तव्यानां पालनं कुर्वन्ति। अस्माभिः दृष्टमस्ति यत् कोऽपि समाजसेवायाः माध्यमेन, अन्यः सेनासेवया, कश्चिच्च आगामि वंशीयान् पाठयित्वा स्वदायित्वं निर्वहति। परं सखायः अस्मासु केचन जनाः एतादृशाः अपि भवन्ति ये जीवनस्य समाप्तेः अनन्तरमपि सामाजिकं जीवनं प्रति स्वदायित्वं निर्वहन्ति। अस्य च कृते तेषां माध्यमं भवति अङ्गदानं। विगतेषु वर्षेषु देशे सहस्राधिकाः जनाः सन्ति यैः मृत्योः अनन्तरं स्वीयाङ्गानां दानार्थं घोषितम्। एषः निर्णयः सुकरः न भवति, परमेषः सङ्कल्पः अनेकेषां प्राणरक्षणं कर्तुं पारयति। अहं तेषां परिवाराणामपि प्रशंसां करिष्यामि यैः स्वीयानां प्रियजनानाम् अन्तिमेच्छायाः समादरः विहितः। अद्यत्वे देशे बह्व्यः संस्थाः अपि अस्यां दिशायाम् अतीव प्रेरकप्रयासं कुर्वाणाः सन्ति। कतिपय संस्थाः जनान् अङ्गदानविषये जागृतान् कुर्वन्ति। अन्याश्च संस्थाः अङ्गदानेच्छुकानां जनानां पञ्जीकरणे साहाय्यं कुर्वन्ति। एतादृशैः प्रयासैः देशे अङ्गदानं प्रति सकारात्मकः परिवेशः उद्भवति। जनानां प्राणाः अपि रक्षमाणाः भवन्ति। मम प्रियाः देशवासिनः, अधुनाहं भारतस्य एतादृशीम् उपलब्धिं भवद्भिः संविभाजयामि येन रोगिणां जीवनं सुकरं भविष्यति, तेषां च समस्याः न्यूनतराः भविष्यन्ति। भवत्सु अनेके जनाः स्युः ये चिकित्सायै आयुर्वेदं, सिद्धं, यूनानिं वा चिकित्सापद्धतिं परिपालयन्ति। परमेते रोगिणः तदा समस्याः अनुभवन्ति यदा अस्याः एव पद्धत्याः कमपि अन्यं चिकित्सकं गच्छन्ति। एतासु चिकित्सा व्यवस्थासु रोगाणां, चिकित्सानाम्, औषधानां च नामानां कृते समानभाषायाः प्रयोगः न भवति। प्रत्येकं वैद्यः स्वकीयेन अभिमतेन रोगस्य नाम, चिकित्साविधिं च लिखति। एवं केनचित् अन्येन चिकित्सकेन स्थित्याः अवबोधनम् अति कठिनं भवति। दशकेभ्यः प्रचलितायाः अस्याः समस्यायाः अपि समाधानम् अधुना अवाप्तमस्ति। अहमेतत् सूचयन् प्रसन्नः अस्मि यत् आयुषमन्त्रालयेन
आयुर्वेद सिद्ध यूनानीनां चिकित्सा संबद्धानां दत्तांशानां शब्दावलीनां च वर्गीकरणं सम्पादितमस्ति। अस्मिन् विश्व स्वास्थ्य संघटनेन अपि साहाय्यम् उपपादितम्। उभयोः प्रयासैः आयुर्वेद यूनानी सिद्धासु पद्धतिषु रोग चिकित्सा संबद्धानां शब्दानां कूटीकरणं सम्पादितमस्ति। अस्याः कूटभाषायाः साहाय्येन इदानीं सर्वे वैद्याः आत्मनः नैदानिके चिकित्सकीये वा विवरणे सदृशीमेव भाषां लेखिष्यन्ति। अस्याः व्यवस्थायाः विशेषलाभः तदा भविष्यति यदा भवन्तः एकस्य चिकित्सकस्य निर्देशपत्रं गृहीत्वा अन्यं वैद्यं प्रति गमिष्यन्ति। तदा अन्यः अपि चिकित्सकः तेनैव निर्देशपत्रेण सम्पूर्णं विवरणम् अवगमिष्यति। भवतः रोगः, चिकित्सा, भवता कानि औषधानि सेवितानि, कियत् कालात् चिकित्सा प्रचलति, केभ्यश्च वस्तुभ्यः प्रत्युर्जस्त्वं भवति चेति सर्वं ज्ञातुं तेन पत्रेण साहाय्यं भविष्यति। अस्य अन्यः लाभः तेषां जनानां कृते भविष्यति ये शोधकार्येषु संलग्नाः सन्ति। अन्यदेशानां वैज्ञानिकाः अपि रोगाणां, औषधानां, तेषां च प्रभावानां विषये सम्पूर्णं विवरणम् अधिगमिष्यन्ति। शोधकार्याणां वृद्ध्या अनेकेषां च वैज्ञानिकानां समायोजनेन एताः चिकित्सापद्धतयः इतोपि श्रेष्ठतरं परिणामं दास्यन्ति। तान् प्रति च जनानां प्रवृत्तिः वर्धिष्यते। अहं विश्वस्तोऽस्मि यदेताभिः आयुष प्रणालिभिः सम्बद्धाः अस्माकं वैद्याः यथाशीघ्रम् एतां कूटव्यवस्थां स्वीकरिष्यन्ति। मम मित्राणि, यदा आयुष चिकित्सा पद्धते चर्चां कुर्वन्नस्मि तदा मम नेत्रयोः सम्मुखे यानुंग जामोह लैगो वर्यायाः चित्रमायाति। सुश्री यानुंगः अरुणाचल प्रदेशस्य निवासिनी अस्ति। हर्बलाख्यस्य प्राकृतौषधैश्च विशेषज्ञा अस्ति। अनया आदिम जनजातेः पारंपरिक चिकित्सा प्रणाल्याः पुनरुज्जीवनाय बहुविधं कार्यं कृतमस्ति। अस्मै योगदानाय अस्यै अस्मिन् वर्षे पद्मसम्मानमपि प्रदत्तमस्ति। इत्थमेव वर्षेऽस्मिन् छत्तीसगढ़स्य हेमचंद मांझी महोदयाय अपि पद्मसम्मानं प्रदत्तमस्ति। वैद्यराजः हेमचंद मांझी वर्योऽपि आयुष चिकित्सा पद्धतेः सहयोगेन जनानां निदानं कुरुते। छत्तीसगढ़स्य नारायणपुरे निर्धन रोगिणां सेवां कुर्वन्तस्य 5 दशकाधिककालः व्यतीतः। अस्माकं देशे आयुर्वेदस्य हर्बलाख्यस्य प्राकृतौषधेश्च यः राशिः निगूढः वर्तते तस्य संरक्षणे सुश्री यानुंग हेमचंद वर्य सदृशानां जनानां महती भूमिका वर्तते। मम प्रियाः देशवासिनः, मन की बात प्रसारणस्य साहाय्येन मम भवतां च यः सम्बन्धः सञ्जातोऽस्ति सः दशकपुरातनः समजायत। सामाजिक प्रसारान्तर्जालिकयोः कालेऽस्मिन् आकाशवाणी आराष्ट्रं योजनस्य शक्ततमा माध्यमभूता अस्ति। आकाशवाण्याः शक्तिः कियत् परिवर्तनम् आनेतुं क्षमास्ति इति अस्याः एकम् अद्भुतोदाहरणं छत्तीसगढ़े दृष्टिपथमायाति। गतेषु प्रायः 7 वर्षेषु अत्र आकाशवाण्या एकस्य लोकप्रियकार्यक्रमस्य प्रसारणं क्रियते, यस्य अभिधानमस्ति हमर हाथी हमर गोठ। नामश्रवणेन भवताम् अनुभूतिः भवितुं शक्नोति यत् आकाशवाणी अथ हाथी इत्युक्ते गजस्य च कः सम्बन्धः भवितुं शक्यते किल। परम् एतदेव हि आकाशवाण्याः वैशिष्ट्यमस्ति। छत्तीसगढ़े आकाशवाण्याः 4 अंबिकापुर, रायपुर, बिलासपुर, रायगढ़ चेति केन्द्रेभ्यः प्रतिसन्ध्या अस्य कार्यक्रमस्य प्रसारणं भवति। एतत् श्रुत्वा च भवन्तः आश्चर्यचकिताः भविष्यन्ति यत् छत्तीसगढ़स्य वनवासिनः, वनस्य निकटवर्तिनश्च जनाः अतिध्यानेन कार्यक्रममिमं शृण्वन्ति। हमर हाथी हमर गोठ इत्यस्मिन् कार्यक्रमे उच्यते यत् गजसमूहः वनस्य कस्मात् भागात् निर्गच्छन् अस्ति इति। सूचनेयम् अत्रस्थेभ्यः जनेभ्यः बहुपयोगिनी भवति। यस्मिन्नपि क्षणे आकाशवाणीतः गजसमूहागमनस्य सूचना लभ्यते ते सावधानाः भवन्ति। यस्मात् पथः गजाः गच्छन्ति तत्र गमनभयमपि निर्गच्छति। अनेन यत्र एकपक्षतः गजसमूहेन सम्भाविता हानिः न्यूना भवति तत्रैव अपरत्र विवरणाकलनेपि सहायता भवति। अनेन
समाकलित विवरणेन भविष्ये गज संरक्षणेपि सुगमता भवति। अत्र गज संबद्धाः सूचनाः सामाजिक प्रसार माध्यमेभ्यः जनेभ्यः प्रदीयन्ते, येन वनान्तिकेभ्यः जनेभ्यः गजैः सह सम्बन्धस्थापने सारल्यम् अनुभूयते। छत्तीसगढ़स्य अस्य अद्भुतोपक्रमस्य अनुभवानां च लाभः राष्ट्रस्य अन्ये वनक्षेत्रवासिनः जनाः अपि स्वीकर्तुं शक्नुवन्ति। मम प्रियाः देशवासिनः, अस्मिन् जान्युआरी मासस्य 25 दिनाङ्के वयं सर्वे राष्ट्रिय मतदातृदिवसं समाचरितवन्तः। अस्माकं गौरवपूर्णानां लोकतान्त्रिकपरम्पराणां कृते एषः महत्त्वपूर्णः दिवसः अस्ति। अद्यत्वे देशे प्रायः 96 कोटिमिताः मतदातारः सन्ति। किं भवन्तः जानन्ति यद् एतत् विवरणं कियत् विशालम् अस्ति इति? एतत् अमेरिकादेशस्य सकलायाः जनसङ्ख्यायाः अपेक्षया प्रायः 3 गुणाधिकम् अस्ति। एतत् सम्पूर्णस्य यूरोपस्य जनसङ्ख्यापेक्षया प्रायः 1.5 गुणाधिकम् अस्ति। यदि वयं मतदानकेन्द्राणां विषये वदामः तर्हि अद्यत्वे देशे तेषां संख्या 10.5 लक्षं यावदस्ति। भारतस्य प्रत्येकं नागरिकः स्वस्य लोकतान्त्रिकाधिकारस्य प्रयोगकरणे समर्थः भवेत् इति मत्वा अस्माकं निर्वाचनायोगः एतादृशेषु स्थानेषु अपि मतदानकेन्द्रं स्थापयति यत्र एकः एव मतदाता अस्ति। देशे लोकतान्त्रिकमूल्यानां सुदृढीकरणाय निरन्तरं प्रयत्नशीलस्य निर्वाचनायोगस्य अहं प्रशंसां कर्तुं वाञ्छामि। मित्राणि, अद्य देशस्य कृते उत्साहस्य विषयः अस्ति यद् विश्वस्य अनेकेषु देशेषु मतदानस्य प्रतिशतं न्यूनतां गच्छति, परं भारते मतदानस्य प्रतिशतं वर्धमानमस्ति। विगतशताब्दस्य 1950-52 वर्षे यदा देशे प्रथमवारं निर्वाचनं जातं तदा मतदातारः केवलं प्रायः प्रतिशतं 45 मतदानं कृतवन्तः। अद्यत्वे एतत् आकलनं बहु वर्धितमस्ति। न केवलं देशे मतदातॄणां संख्या वर्धिता, अपितु मतदानेपि वृद्धिः अभवत्। अस्माकं युवमतदातारः समधिकान् पञ्जीकरणावसरान् प्राप्नुयुः इति मत्वैव प्रशासनेन विधावपि परिवर्तनं कृतम्। मतदातॄणां जागरूकतां वर्धयितुं समुदायस्तरेषु बहवः प्रयत्नाः क्रियन्ते इति ज्ञात्वापि अहं प्रसन्नोऽस्मि। केचन जनाः मतदानविषये मतदातॄन् सूचयितुं प्रतिद्वारं गच्छन्ति, कुत्रचित् चित्रं कृत्वा कुत्रचित् वीथिनाटकैश्च युवानः आकृष्टाः क्रियन्ते। एतादृशः प्रत्येकं प्रयासः अस्माकं लोकतन्त्रस्य उत्सवे भिन्नवर्णान् योजयति। मन की बात प्रसारणस्य माध्यमेन अहं प्रथमवारिकमतदातॄन् मतदातृसूच्यां स्वनामानि अवश्यमेव योजयन्तु इति निवेदयामि। ते नेशनल वोटर सर्विस पोर्टल इति राष्ट्रीय मतदातृ सेवा पटलं, वोटर हेल्पलाइन ऐप इति मतदातृ सहायता साधनं चित्येतयोः माध्यमेन सहजतया तत् ऑनलाइन इति आन्तर्जालिकेन विधिना पूर्णं कर्तुं शक्नुवन्ति। भवता सर्वदा भाव्यं यद् भवतः एकमतेन देशस्य भाग्यं परिवर्तयितुं शक्यते, देशस्य भाग्यं निर्मातुमपि शक्यते। मम प्रियाः देशवासिनः, अद्य जान्युआरी मासस्य 28तमः दिनाङ्कः भारतस्य द्वयोः महत् व्यक्तित्वयोः जन्मदिवसः अपि अस्ति, यौ हि भिन्न भिन्न कालेषु देशभक्तेः उदाहरणं स्थापितवन्तौ। अद्य राष्ट्रं पंजाब केसरी लाला लाजपतराय वर्याय श्रद्धाञ्जलिम् अर्पयति। लालावर्यः स्वातन्त्र्य संघर्षस्य योद्धा आसीत्, यः अस्मान् विदेश शासनात् मोचयितुं स्वप्राणाहुतिम् अयच्छत्। लालाजीवर्यस्य व्यक्तित्वं केवलं स्वातन्त्र्य संघर्षे एव सीमितं नासीत्, सः अतीव दूरदर्शी आसीत्। पंजाब नेशनल बैंक इति वित्तकोषस्य निर्माणे, अन्यासु अनेकासु संस्थासु च तस्य महती भूमिका आसीत्। तस्य उद्देश्यं केवलं देशात् विदेशिनां निष्कासनमेव नासीत्, अपितु देशाय आर्थिक बलं प्रदातुम् एका विशिष्टा दृष्टिः अपि तस्य चिन्तनस्य महत्वपूर्णः भागः आसीत्। तस्य विचारैः त्यागेन च भगत सिंहस्य जीवनोपरि अपि महान् प्रभावः पातितः। अद्य फील्ड मार्शल
केयं करियप्पावर्याय श्रद्धापूर्वकं श्रद्धाञ्जलि समर्पणस्यापि दिवसः अस्ति। सः इतिहासस्य महत्वपूर्णे कालखण्डे अस्माकं सेनायाः नेतृत्वं कृत्वा साहसस्य शौर्यस्य च उदाहरणं स्थापितवान्। अस्माकं सेनायाः शक्तिकरणे तस्य महत्वपूर्णं योगदानम् अस्ति। मम प्रियाः देशवासिनः, अद्य भारतं क्रीडा जगति प्रतिदिनं नूतनाम् उन्नतिं स्पृशति। क्रीडा जगति प्रगत्यै महत्वपूर्णम् अस्ति यत् क्रीडकाः यथासम्भवं क्रीडायाः अवसरान् प्राप्नुयुः, तथा च देशे उत्तम क्रीडा प्रतियोगितानाम् आयोजनान्यपि भवन्तु इति। एतत् चिन्तयित्वा एव अद्य भारते नूतनानां क्रीडा प्रतियोगितानाम् आयोजनानि क्रियन्ते। सम्प्रति कतिपयदिनेभ्यः पूर्वमेव चेन्नईनगरे खेलो इंडिया युवक क्रीडानाम् उद्घाटनं जातम्। अस्मिन् क्रीडोत्सवे देशस्य 5,000 क्रीडकाः भागं गृह्णन्ति। अहं प्रसन्नोऽस्मि यत् सम्प्रति भारते एतादृशाः नूतनाः मञ्चाः निरन्तरं निर्मीयन्ते यत्र क्रीडकाः स्वक्षमतां प्रदर्शयितुम् अवसरं प्राप्नुवन्ति। एतादृशः अन्यतमः मञ्चः निर्मितः अस्ति समुद्रतटक्रीडा, यस्याः आयोजनं दीवनगरे अभवत्। भवन्तः जानन्ति यत् दीव इति संघराज्यं सोमनाथम् अतिनिकषा अस्ति। एताः समुद्रतटक्रीडाः वर्षेऽस्मिन् एव दीवनगरे आयोजिताः आसन्। एषा भारतस्य प्रथमा बहुक्रीडात्मिका समुद्रतटक्रीडा आसीत्। एतासु टग ऑफ वॉर, सी स्विमिंग, पेनकॉक, सिलाट, मल्लखम्ब, बीच वॉलीबॉल, बीच कबड्डी, बीच सॉकर, बीच बॉक्सिंग इत्यादि क्रीडा स्पर्धाः आसन्। अस्मिन् आयोजने प्रत्येकं प्रतियोगिना स्वप्रतिभां दर्शयितुं प्रचुरः अवसरः प्राप्तः। तथा च भवान् आश्चर्यचकितः भविष्यति यत् अस्यां स्पर्धायां बहवः क्रीडकाः तेभ्यः राज्येभ्यः आगताः येषां समुद्रेण सह कोऽपि सम्बन्धः नासीत्। अस्यां स्पर्धायां मध्यप्रदेशः अधिकानि पदकानि प्राप्तवान्, यत्र कोऽपि समुद्रतटः एव नास्ति। क्रीडां प्रति एषा संलग्नता एव कमपि देशं क्रीडा जगतः मूर्धन्यं निर्मापयति। मम प्रियाः देशवासिनः, समयेऽस्मिन् मया सह मन की बात इत्यत्र एतदेव अलम्। फेब्रुवरी मासे पुनः भवता सह सम्भाषिष्ये। देशस्य जनानां सामूहिक वैयक्तिक प्रयत्नैश्च देशः कथं प्रगतिशीलः भवति इति विषये अस्माकं ध्यानं भविष्यति। मित्राणि, श्वः 29 दिनाङ्के प्रातः 11 वादने अस्माकं परीक्षा पे चर्चा इत्यपि भविष्यति। परीक्षा पे चर्चा इत्यस्य 7मं संस्करणं भविष्यति। एषः अन्यतमः कार्यक्रमः अस्ति यस्य अहं सर्वदा प्रतीक्षां करोमि। एतेन छात्रैः सह संवादावसरः प्राप्यते, तेषां परीक्षा सम्बद्धां चिन्तामपि न्यूनीकर्तुं प्रयते। विगतेषु 7 वर्षेषु परीक्षा पे चर्चा इति शिक्षा परीक्षा सम्बद्धेषु विविध विषयेषु चर्चायै अतीव उत्तम माध्यमरूपेण उद्भूतमस्ति। अहं प्रसन्नः अस्मि यत् अस्मिन् समये सपाद 2 कोटिभ्यः अधिकाः छात्राः एतदर्थं पञ्जीकरणं कृतवन्तः, स्वीयविचारान् अपि दत्तवन्तः। अहं सूचयामि यत् यदा वयं प्रथमवारं 18-2000 वर्षे इमं कार्यक्रमम् आरब्धवन्तः तदा एषा संख्या केवलं 22,000 एव आसीत्। छात्रान् प्रेरयितुं, परीक्षायाः समाह्वान विषये जागरूकतां प्रसारयितुं च बहवः नवीनाः प्रयासाः कृताः सन्ति। अहं भवद्भ्यः सर्वेभ्यः, विशेषतः युवभ्यः छात्रेभ्यश्च आग्रहं करोमि यत् श्वः भवन्तः अधिकाधिकसंख्यायां सम्मिलिताः भवेयुः इति। अहमपि भवद्भिः सह वार्तालापं कृत्वा प्रसन्नताम् अनुभविष्यामि। एतैः वचनैः सह अहं मन की बात इत्यस्मात् उपाख्यानात् भवद्भ्यः सौप्रस्थानिकम् आकाङ्क्षे। शीघ्रमेव पुनर्मेलिष्यामः। धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।